श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। तं च प्रतिमकर्माणम्। तं च प्रतिमकर्माणम्। अचिन्त्य बलपौरुषम्। अचिन्त्य बलपौरुषम्। तं च प्रतिमकर्माणम्। तं च प्रतिमकर्माणम्। अचिन्त्य बलपौरुषम्। अचिन्त्य बलपौरुषम्। द्वारदेशमनुप्राप्तम्। द्वारदेशमनुप्राप्तम्। ददर्श हनुमान् कपिः। ददर्श हनुमान् कपिः। द्वारदेशमनुप्राप्तम्। द्वारदेशमनुप्राप्तम्। ददर्श हनुमान् कपिः। ददर्श हनुमान् कपिः। तं च प्रतिमकर्माणम् अचिन्त्य बलपौरुषम् द्वारदेशमनुप्राप्तम् ददर्श हनुमान् कपिः। दीपिकाभिरनेकाभिः। दीपिकाभिरनेकाभिः। समन्तादवभासितम्। समन्तादवभासितम्। दीपिकाभिरनेकाभिः। दीपिकाभिरनेकाभिः। समन्तादवभासितम्। समन्तादवभासितम्। गन्धतैलावसिक्ताभिः। गन्धतैलावसिक्ताभिः। ध्रियमाणाभिरग्रतः। ध्रियमाणाभिरग्रतः। गन्धतैलावसिक्ताभिः। गन्धतैलावसिक्ताभिः। ध्रियमाणाभिरग्रतः। ध्रियमाणाभिरग्रतः। दीपिकाभिरनेकाभिः समन्तादवभासितम् गन्धतैलावसिक्ताभिः ध्रियमाणाभिरग्रतः। कामदर्पमदैर्युक्तम्। कामदर्पमदैर्युक्तम्। जिह्मताम्रायते क्षणम्। जिह्मताम्रायते क्षणम्। कामदर्पमदैर्युक्तम्। कामदर्पमदैर्युक्तम्। जिह्मताम्रायते क्षणम्। जिह्मताम्रायते क्षणम्। समक्षमिव कन्दर्पम्। समक्षमिव कन्दर्पम्। अपविद्धशरासनम्। अपविद्धशरासनम्। समक्षमिव कन्दर्पम्। समक्षमिव कन्दर्पम्। अपविद्धशरासनम्। अपविद्धशरासनम्। कामदर्पमदैर्युक्तम् जिह्मताम्रायते क्षणम् समक्षमिव कन्दर्पम् अपविद्धशरासनम्। मथितामृतफेनाभम्। मथितामृतफेनाभम्। अरजो वस्त्रमुत्तमम्। अरजो वस्त्रमुत्तमम्। मथितामृतफेनाभम्। मथितामृतफेनाभम्। अरजो वस्त्रमुत्तमम्। अरजो वस्त्रमुत्तमम्। सलीलमनुकर्षन्तम्। सलीलमनुकर्षन्तम्। विमुक्तं सक्तमङ्गदे। विमुक्तं सक्तमङ्गदे। सलीलमनुकर्षन्तम्। सलीलमनुकर्षन्तम्। विमुक्तं सक्तमङ्गदे। विमुक्तं सक्तमङ्गदे। मथितामृतफेनाभम् अरजो वस्त्रमुत्तमम् सलीलमनुकर्षन्तम् विमुक्तं सक्तमङ्गदे। तं पत्रविटपे लीनः। तं पत्रविटपे लीनः। पत्रपुष्पघनावृतः। पत्रपुष्पगणावृतः। तं पत्रविटपे लीनः। तं पत्रविटपे लीनः। पत्रपुष्पघनावृतः। पत्रपुष्पगणावृतः। समीपम् उपसङ्क्रान्तम्। समीपमुपसङ्क्रान्तम्। निध्यातुम् उपचक्रमे। विद्यातुमुपचक्रमे। समीपम् उपसङ्क्रान्तम्। समीपमुपसङ्क्रान्तम्। निध्यातुम् उपचक्रमे। विद्यातुमुपचक्रमे। तं पत्रविटपे लीनः पत्रपुष्पगणावृतः समीपमुपसङ्क्रान्तम् विद्यातुम् उपचक्रमे। अवेक्षमाणस्तु ततो। अवेक्षमाणस्तु ततो। ददर्श कपिकुञ्जरः। ददर्श कपिकुञ्जरः। अवेक्षमाणस्तु ततो। अवेक्षमाणस्तु ततो। ददर्श कपिकुञ्जरः। ददर्श कपिकुञ्जरः। रूपयौवनसम्पन्ना। रूपयौवनसम्पन्ना। रावणस्य वरस्त्रियः। रावणस्य वरस्त्रियः। रूपयौवनसम्पन्ना। रूपयौवनसम्पन्ना। रावणस्य वरस्त्रियः। रावणस्य वरस्त्रियः। अवेक्षमाणस्तु ततो ददर्श कपिकुञ्जरः। रूपयौवनसम्पन्ना रावणस्य वरस्त्रियः। ताभिः परिवृतो राजा। ताभिः परिवृतो राजा। सुरूपाभिर्महायशाः। सुरूपाभिर्महायशाः। ताभिः परिवृतो राजा। ताभिः परिवृतो राजा। सुरूपाभिर्महायशाः। सुरूपाभिर्महायशाः। तन्मृगद्विजसङ्घुष्टम्। तन्मृगद्विजसङ्गुष्टम्। प्रविष्टप्रमदावनम्। प्रविष्टप्रमदावनम्। तन्मृगद्विजसङ्घुष्टम्। तन्मृगद्विजसङ्गुष्टम्। प्रविष्टः प्रमदावनम्। प्रविष्टप्रमदावनम्। ताभिः परिवृतो राजा सुरूपाभिर्महायशाः। तन्मृगद्विजसङ्गुष्टम् प्रविष्टप्रमदावनम्। क्षीभो विचित्राभरणः। क्षीबो विचित्राभरणः। शङ्कुकर्णो महाबलः। शङ्कुकर्णो महाबलः। क्षीभो विचित्राभरणः। क्षीबो विचित्राभरणः। शङ्कुकर्णो महाबलः। शङ्कुकर्णो महाबलः। तेन विश्रवसः पुत्रः। तेन विश्रवसः पुत्रः। तदृष्ट्वा राक्षसाधिपः। स दृष्ट्वा राक्षसाधिपः। तेन विश्रवसः पुत्रः। तेन विश्रवसः पुत्रः। स दृष्ट्वा राक्षसाधिपः। स दृष्ट्वा राक्षसाधिपः। क्षीबो विचित्राभरणः शङ्कुकर्णो महाबलः। तेन विश्रवसः पुत्रः स दृष्ट्वा राक्षसाधिपः। वृतः परमनारीभिः। वृतः परमनारीभिः। ताराभिरिव चन्द्रमाः। ताराभिरिव चन्द्रमाः। वृतः परमनारीभिः। वृतः परमनारीभिः। ताराभिरिव चन्द्रमाः। ताराभिरिव चन्द्रमाः। तं ददर्श महातेजाः। तं ददर्श महातेजाः। तेजोवन्तं महाकपिः। तेजोवन्तम् महाकपिः। तं ददर्श महातेजाः। तं ददर्श महातेजाः। तेजोवन्तं महाकपिः। तेजोवन्तम् महाकपिः। वृतः परमनारीभिः ताराभिरिव चन्द्रमाः। तं ददर्श महातेजाः तेजोवन्तम् महाकपिः। रावणोऽयं महाबाहुः। रावणोऽयम् महाबाहुः। इति सञ्चिन्त्य वानरः। इति सञ्चिन्त्य वानरः। रावणोऽयं महाबाहुः। रावणोऽयम् महाबाहुः। इति सञ्चिन्त्य वानरः। इति सञ्चिन्त्य वानरः। सोऽयमेव पुरा शेते। सोऽयमेव पुरा शेते। पुरमध्ये गृहोत्तमे। पुरमध्ये गृहोत्तमे। सोऽयमेव पुरा शेते। सोऽयमेव पुरा शेते। पुरमध्ये गृहोत्तमे। पुरमध्ये गृहोत्तमे। रावणोऽयम् महाबाहुः इति सञ्चिन्त्य वानरः। सोऽयमेव पुरा शेते पुरमध्ये गृहोत्तमे। अवप्लुतो महातेजा। अवप्लुतो महातेजा। हनुमान् मारुतात्मजः। हनुमान् मारुतात्मजः। अवप्लुतो महातेजा। अवप्लुतो महातेजा। हनुमान् मारुतात्मजः। हनुमान् मारुतात्मजः। सतताप्युग्रतेजाः। सतताप्युग्रतेजाः। सन्निर्धूतस्तस्य तेजसा। सन्निर्धूतस्तस्य तेजसा। सतताप्युग्रतेजाः। सतताप्युग्रतेजाः। तेजाः। सन्निर्धूतस्तस्य तेजसा। सन्निर्धूतस्तस्य तेजसा। अपप्लुतो महातेजा हनुमान् मारुतात्मजः। स तथाप्युग्रतेजाः सन्निर्धूतस्तस्य तेजसा। पत्रगुल्मान्तरे सक्तः। पत्रगुल्मान्तरे सक्तः। हनुमान् संवृतोऽभवत्। हनुमान् संवृतोऽभवत्। पत्रगुल्मान्तरे सक्तः। पत्रगुल्मान्तरे सक्तः। हनुमान् संवृतोऽभवत्। हनुमान् संवृतोऽभवत्। सताम् असितः केशान्ताम्। सतामसितकेशान्ताम्। शुश्रोणीं संहतस्तनीं। शुश्रोणीं संहतस्तनीम्। सताम् असितकेशान्ताम्। सतामसितकेशान्ताम्। शुश्रोणीं संहतस्तनीं। शुश्रोणीं संहतस्तनीम्। पत्रगुल्मान्तरे सक्तः हनुमान् संवृतोऽभवत्। सतामसितकेशान्ताम् शुश्रोणीं संहतस्तनीम्। दिदृक्षोरसितापाङ्गाम्। दिदृक्षोरसितापाङ्गाम्। उपावर्तत रावणः। उपावर्तत रावणः। दिदृक्षोरसितापाङ्गाम्। दिदृक्षोरसितापाङ्गाम्। उपावर्तत रावणः। उपावर्तत रावणः। दिदृक्षोरसितापाङ्गाम् उपावर्तत रावणः। इत्यार्षे। इत्यार्षे। श्रीमद् रामायणे। श्रीमद् रामायणे। वाल्मीकीये। वाल्मीकीये। आदिकाव्ये। आदिकाव्ये। चतुर्विंशतिसहस्रिकायां। चतुर्विंशतिसहस्रिकायां। संहितायां। संहितायां। सुन्दरकाण्डे। सुन्दरकाण्डे। रावणागमनं नाम। रावणागमनं नाम। अष्टादशः सर्गः। अष्टादशः सर्गः। श्रीहरये हरये नमः। श्रीहरये नमः। श्रीहरये।